सुप्रभातं मित्राणि नमः संस्कृताय सम्प्रति वार्ताः श्रूयन्ताम् नरेन्द्रमोदिना प्रधानी स्थानाय प्रमाणवचनम् नवदेहली निरन्तरं तृतीयवारं प्रधानीभूतः श्री नरेन्द्र मोदी भानुवारे सायं सपादसप्तवादने स्वस्य संपुटसदस्यैः प्रमाणवचनं स्व्यकरोत्। एतेन प्रधानिनो नेहरूनन्तरं तृतीयवारं प्रधानी सञ्जातः इति यशः मोदिः प्राप्नोत्। शुक्रवासरे प्रातः एनडीए मैत्रिकूट मित्राणि भारतीय जनता पक्षः जेडीयू टीडीपी अन्यपक्षानां सदस्याः मोदिः एनडीए मित्रकूटस्य नायकरूपेण सर्वानुमत्या चितवन्तः। शुक्रवासरे प्रातः एनडीए मैत्रिकूट मित्राणि भारतीय जनता पक्षः जेडीयू टीडीपी अन्यपक्षानां सदस्याः मोदीं एनडीए मित्रकूटस्य नायकरूपेण सर्वानुमत्या चितवन्तः। सायं मोदिः राष्ट्रपतिं मुर्मुवर्यां मिलित्वा सर्वकारस्य रचनायै न्यवेदयत्। एतत् पुरस्कृतवती राष्ट्रपतिः मोदीं सर्वकारस्य रचनायै सहामहवयत्। अपि च मोदीं प्रधानरूपेण नियोजनमकरोत्। पाकिस्तानाय अमेरिकया आघातः। टेक्सास् प्रशस्तिप्राप्तेः आत्मविश्वासेन इदानीं T20 विश्वचषके न्यस्तदृष्ट्या क्रीडाङ्गणं प्रविष्टो पाकिस्तानगणः प्रथमस्पर्धायां पराजयस्य आघातं प्राप्नोत्। आतिथेयम् अमेरिकागणं विरुध्य गुरुवासरे रात्रौ सरलजयेन शुभारम्भस्य निरीक्षायामासीत्। पाकिस्तानगणः परं निकृष्टयस्ति प्रयोगः, कन्दुकक्षेपणं, क्षेत्ररक्षणम् इत्येतैः प्रयासे पराभवामलभत। शततं द्वितीयेन जयेन अमेरिकायाः वल्लकन्दुकक्रीडालूनां गणः ए गणे अग्रस्थानमारोहत। शततं द्वितीयेन जयेन अमेरिकायाः वल्लकन्दुकक्रीडालूनां गणः ए गणे अग्रस्थानमारोहत। लोकसभा निर्वाचने 65.97% मतदानम्। नवदेहली अष्टादशे लोकसभा निर्वाचने पत्र मतदानम् अतिरिच्य 65.97% मतदानम् अभवत् इति निर्वाचनायोगो सूचयत्। मुख्य निर्वाचनायुक्तः राजीव कुमारः आहत्य 64.2 नागरिकाः स्वाधिकारं मतदानेन प्रादर्शयन्। 65.97% मतदानं विद्युन्मान यन्त्राणां द्वारा सञ्जातम्। गते निर्वाचने 67.40% मतदानम् अभवत्। तदा भारतम् 91.20 कोटि मतदातृभिः युक्तमवर्तत। एतन्मध्ये तदा भारतम् 91.20 कोटि मतदातृभिः युक्तमवर्तत।
एतन्मध्ये 61.5 मतदानं प्रवृत्तम्। अस्मिन् निर्वाचने मतदातॄणां संख्या 97.88 सद्यः काल एव राज्यानां केन्द्रप्रशासित सद्यः काल एव राज्यानां केन्द्रप्रशासितप्रदेशानां पत्रमतदानस्य विवरणं लभ्यते। तत् शीघ्रं प्रकाश्यते इति पत्रिकागोष्ठ्यां राजीवकुमारः अकथयत्। पदत्यागो मास्तु। नवदेहली लोकसभायाः निर्वाचने महाराष्ट्रे भारतीय जनता पक्षः कुत्सितं प्रदर्शेन पदत्यागो मास्तु। नवदेहली लोकसभायाः निर्वाचने महाराष्ट्रे भारतीय जनता पक्षः कुत्सितं प्रदर्शनमपश्यदिति पदत्यागाय उपमुख्यमन्त्री देवेन्द्रः दृढं निर्धारं स्वीकरोत्। परम् एतस्य प्रस्तावं तिरस्कृतवान्। भारतीय जनता पक्षस्य ज्येष्ठः नायकः अमित शाह वर्यः पदत्यागो मास्तु, स्वस्थाने एव अग्रे प्रचलतु इति असूचयत्। गुरुवासरे रात्रौ फडणवीस अमित शाहं मिलित्वा पदत्यागं संसूच्य भाजप पक्षस्य संघटना आवश्यकी इति सूचितवान्। तदा अमित शाह तस्य पदत्याग निर्धारणं न पुरस्करोत्। आह्वानं प्रदत्तम्। उक्रेन अनुकूले समये उक्रेन देशं प्रत्यागच्छतु इति उक्रेन देशस्य अध्यक्षः व्लादिमीर उक्रेन अनुकूले समये उक्रेन देशे प्रत्यागच्छतु। पुनः पठामः। उक्रेन अनुकूले समये उक्रेन देशं प्रत्यागच्छतु इति उक्रेन देशस्य अध्यक्षः व्लादिमीर ज़ेलेन्स्किः प्रधानिने नरेन्द्र मोदिने आह्वानं प्रायच्छत्। उभयोः नायकयोः मध्ये दूरवाणी सम्भाषणं समजनि। तस्मिन् समये तेन आह्वानं प्रादाय। सम्भाषणावसरे ज़ेलेन्स्की लोकसभानिर्वाचने विजयलाभाय मोदीम् अभ्यनन्दत्। सम्भाषणावसरे ज़ेलेन्स्की लोकसभानिर्वाचने विजयलाभाय मोदीम् अभ्यनन्दत्। शीघ्रमेव सर्वकारं संरचयतु इति आशंसच्च। भारतीय जनानाम् अनुकूलाय निरन्तरम् उत्पादक सहकाराय च स्वेच्छां प्रकटयन् ज़ेलेन्स्किः अग्रिमायां जागतिक शृङ्गसभायां भारतदेशस्य भागवहनस्य आवश्यकतां प्रास्तौत्। एवमेव सः उन्नतस्तरे भारतस्य निश्चितार्थतामपि सम्भाषणे न्यरूपयत्। पुनर्पठामः। एवमेव सः उन्नतस्तरे भारतस्य निश्चितार्थतामपि सम्भाषणे न्यरूपयत्।